सव्यभिचारो अनैकान्तिकः इति अनैकान्तिकरूपहेत्वाभासस्य विषये इदानीं वक्तव्यम् अस्ति। सव्यभिचारो अनैकान्तिकः विपक्षेऽपि वर्तमानः इति यावत् विपक्षेऽपि विद्यमानः हेतुः अनैकान्तिकः इति साध्याभावदि वर्तते इति स एव साधारण इति च उच्यते। यथा अनित्यः शब्दः प्रमेयत्वात् तत्र अनित्यत्वाभावदि नित्ये पदार्थेऽपि प्रमेयत्वं वर्तते इति प्रमेयत्वहेतुः अनैकान्तिकः। अत्र हि प्रमेयत्वं नित्येष्वपि वर्तते इति अनैकान्तिकम्। यत्र तु विपक्षवृत्तित्वं सन्दिग्धं सः सन्दिग्ध अनैकान्तिकः इति। यथा क्षणिकाः भावाः सत्त्वात् इत्यत्र क्षणिकत्वेपि सत्त्वस्य बाधाभावात् अक्षणिकत्वेपि सत्त्वस्य बाधाभावात् विपक्षवृत्तिः शङ्किता भवति। विपक्षवृत्तित्वं शङ्कितं भवति इत्युक्ते क्षणिकत्वाभाववति सत्त्वं वर्तते वा न वा इति सन्देहदशयं। वस्तुगत्या सन्देहः अस्ति वा निश्चयः अस्ति इति वक्तुं शक्यते खलु। साध्याभावद्वृत्तित्वं निश्चितं भवितुमर्हति खलु। क्षणिकाभावत्यपि सत्त्वं क्षणिकत्वाभावति सत्त्वम् अस्ति इति निश्चयः भवितुमर्हति खलु। न तत्र बौद्धानां प्रयोगस्तु ये सन्तः ते क्षणिकाः इति व्याप्तिं पुरस्कृत्य ते प्रयोगं कुर्वन्ति, अनुमानं प्रयुञ्जते बौद्धाः। यतः सत्त्वं नाम अर्थक्रियाकारित्वम् इत्यस्ति। अर्थक्रियाकारित्वं नाम कारणत्वं। तत्र यदि क्षणिकत्वं न स्यात् तर्हि क्रमिककार्योत्पादकत्वं न स्यात् इति ते तर्कं प्रदर्शयन्ति क्षणिकत्वसमर्थनाय। तर्हि क्षणिकत्वसमर्थनाय यदा तर्कोऽपि प्रयुज्यते तदानीं क्षणिकत्वं यद्यत् यत्र यत्र सत्त्वं वर्तते अर्थक्रियाकारित्वरूपं सत्त्वं तत्र क्षणिकं न वा इति संशयः भवत्येव। बौद्धानां तर्कं यदा शृणोति तत्र प्रतितर्कः न ज्ञायते, तस्यां दशायां संशयो भवति। किन्तु इदानीं सत्त्ववती क्षणिकं वा न वा इति संशयः नास्ति खलु। क्षणिकत्वाभावति सत्त्वमस्ति वा न वा इति संशयः। उभयमपि भवति। इदानीं तथा परस्परव्याप्तिरेव उच्यते। समव्याप्ति तदनुमानप्रयोगदशायां संशयो भवति इति। क्षणिकाः भावाः सत्त्वादित्यत्र अक्षणिकत्वेपि सत्त्वस्य बाधाभावात् विपक्षवृत्तिः शङ्किता भवति। विपक्षवृत्तित्वं शङ्कितं भवति इत्याशयः। विपक्षवृत्तिः शङ्किता भवति। सति सपक्षे पक्षमात्रवृत्तिरसाधारणः इति हेत्वाभासान्तरम् असाधारणः इति। यथा नित्या भूः गन्धवत्वात् इति इदं पूर्वम् उक्तमस्ति। नित्यत्ववति सपक्षे गन्धवत्वं निश्चितं नास्ति, गन्धवत्वाभावे एव निश्चितः इति कृत्वा किं साधारणः दोषः असाधारणः इति दोषः अस्ति इति। यथा नित्याभूः गन्धवत्वात् इति केचित् पुनराहुः असाधारणोऽप्यनैकान्तिक एव। केचित् इत्युक्ते तार्किकाः असाधारणोऽप्यनैकान्तिक एव। यथा खलु अन्वयस्य विपक्षेऽपि वर्तनात् प्रमेयत्वस्य व्यभिचारित्वम् एवं व्यतिरेकस्यापि स्वस्थानभूतं विपक्षमतिक्रम्य सर्वेषु सपक्षेष्वपि वर्तनात् गन्धवत्वस्यापि व्यभिचारित्वम् अस्ति इति। असाधारणस्यापि अनैकान्तिकत्वं कथम् इत्युक्ते इदानीं साधारणस्य अनैकान्तिकत्वं कथमुच्यते इत्युक्ते विपक्षेऽपि हेतुसत्त्वं नाम साध्याभाववति विपक्षे हेतुसत्त्वं हेतोरन्वयः वर्तते इति कृत्वा साधारणस्य अनैकान्तिकत्वं व्यभिचारित्वम् उच्यते। इदानीम् असाधारणस्य कथं वर्तते इत्युक्ते साध्यवति हेतोरभावः वर्तते इति। हेतोः किं व्यतिरेकः साध्यवति वर्तते इति। सपक्षे हेत्वभावः वर्तते
इति असाधारणः इति विपक्षे हेतुसत्वम् इति किं साधारणः इति यथा खलु अन्वयस्य विपक्षेऽपि वर्तनात् प्रमेयत्वस्य व्यभिचारित्वम् अन्वयस्य इत्युक्ते हेतोरन्वयस्य विपक्षेऽपि वर्तनात् प्रमेयत्वस्य व्यभिचारित्वं यथा उच्यते तद्वदेव एवं व्यतिरेकस्यापि स्वस्थानभूतं विपक्षम् अतिक्रम्य सर्वेषु सपक्षेष्वपि वर्तनात् गन्धवत्वस्यापि व्यभिचारित्वम् अस्ति इति सत्यं किन्तु अन्वयस्यैव स्वस्थानाद् अधिलङ्घनं व्यभिचारतया ख्यातं क्लिष्टस्त्वदुदितः क्रमः तेन साधारणस्यैव व्यभिचारित्वमीरितं हेत्वाभासान्तरत्वेन च असाधारण ईरितः तं सामान्यतया उक्तमित्येव वक्तुं शक्यते इत्युक्ते यत्र अन्वयस्य स्वस्थानाद् अधिलङ्घनम् अन्यत्र गमनं भवति तत्रैव व्यभिचारित्वम् अन्यत्र इत्युक्ते व्यतिरेकस्य स्वस्थानाद् अधिलङ्घनमस्ति चेत् तत्र किं व्यभिचारित्वं नास्ति इति सामान्यतः उच्यते तावदेव कुतः इत्युक्ते अग्रे तथा अस्तु वा अस्ति चेत् तथा उच्यते चेत् तथा अस्तु इत्यपि उच्यते तेन साधारणस्यैव व्यभिचारित्वम् ईरितं हेत्वाभासान्तरत्वेन च असाधारण ईरितः यद्वा त्वदुक्तमार्गेण तस्यापि व्यभिचारतः अनैकान्तिकतैव अस्तु नास्माकं काचन क्षतिः अनैकान्तिकता एव अस्तु तथापि दोषो नास्ति इति त्वदुक्तरीत्या इत्युक्ते अन्वयस्य स्वस्थानाधिलङ्घनात् व्यभिचारित्वं यथा नाम हेतोरन्वयस्य स्वस्थानाधिलङ्घनात् व्यभिचारित्वं यथा तद्वदेव हेतोः व्यभिचारस्य स्वस्थानाधिलङ्घनात् व्यभिचारित्वम् अस्तु इति तस्मात् त्रयथा चतुर्था वा हेत्वाभासाः व्यवस्थिताः पञ्चधा तार्किकाः प्राहुः षोडा अन्ये तदसङ्गतम् त्रयथा इति कथम् इत्युक्ते अनेकान्तिक असाधारणयोरैक्ये इत्युक्ते साधारणः असाधारणः इति अनेकान्तिकः इति एकः भेदः अस्ति इति स्वीक्रियते चेत् तथा सति त्रयथा हेत्वाभासाः अन्यथा उक्तरीत्या चतुर्था भवति इत्युक्ते असिद्धिः विरोधः अनेकान्तिकता एवम् असाधारण्यम् इति तस्मात् त्रयथा चतुर्था वा हेत्वाभासाः व्यवस्थिताः पञ्चधा तार्किकाः प्राहुः षोडा अन्ये तदसङ्गतम् क्रमेण उच्यते असिद्धविरुद्ध अनैकान्तिकप्रकरणसमकालात्ययापतिष्ठभेदेन पञ्चधा इति तार्किकाः असिद्धः विरुद्धः अनैकान्तिकः प्रकरणसमः इत्युक्ते सत्प्रतिपक्षः कालात्ययापतिष्ठः इति बाधः कालात्ययापतिष्ठस्य किं जातम् इत्युक्ते इदानीं प्रतिज्ञाभासे अन्तर्भावः कृतः तर्हि तस्य हेत्वाभासे अन्तर्भावो नास्ति प्रकरणसमस्य विषये वक्तव्यमस्ति तदग्रे उच्यते अन्यत् असिद्धः विरुद्धः अनैकान्तिकः इति एतत् त्रयं स्वीकृतम् अप्रयोजकः षष्ठः इति केचित् अनध्यवसितः एव षष्ठः इति भासर्वज्ञः नैयायिकैकदेशी तस्यापि क्रमेण खण्डनं वर्तते तत्र प्रतिहेतुमान् हेतुः प्रकरणसमः सत्प्रतिपक्षः इति च उच्यते प्रतिहेतुमान् हेतुः इत्युक्ते साध्याभावसाधकः हेतुः प्रतिहेतुः यस्य हेतुः वर्तते सः हेतुः प्रकरणसमः सत्प्रतिपक्षः इति तत्र प्रतिहेतुमान् हेतुः प्रकरणसमः सत्प्रतिपक्षः इति च उच्यते यथा अप्रत्यक्षो वायुः अरूपवत्वात् मनोवत् प्रत्यक्षो वायुः स्पर्शवत्वात् घटवत् इत्यत्र अरूपवत्वं वायोः अप्रत्यक्षत्वसाधकं तस्य अभावस्य इत्युक्ते प्रत्यक्षत्वसाधकं भवति स्पर्शवत्वहेतुः तर्हि अरूपवत्वहेतोः स्पर्शवत्वहेतुः प्रतिहेतुः तादृशस्पर्शवत्वरूपप्रतिहेतुमत्वात् अरूपवत्वहेतुः सत्प्रतिपक्षः इति सोऽयम् उक्तेषु एव अन्तर्भावयितव्यः सोऽयम् इत्युक्ते
एतादृश प्रतिहेतुमान् हेतुः इति यः दोषः सः उक्तेषु एव इत्युक्ते हेत्वाभासे वा अथवा प्रतिज्ञाभासे वा तस्य अन्तर्भावः कर्तुं शक्यते इति। तथा हि तुल्यबलं विरुद्धहेतुद्वयं तावत् न सम्भवति। यदि हेतुद्वयं तुल्यबलं स्यात् तर्हि किं भवति, विरुद्ध किं साध्यद्वयं तत्र पक्षे सिद्धं स्यात् अनुमानेन, तेन किं किं वस्तुसिद्धिरेव न भवति इति वक्तुं शक्यते। सोऽयम् उक्तेषु एव अन्तर्भावयितव्यः। तथा हि तुल्यबलं विरुद्धहेतुद्वयं तावत् न सम्भवति। तथा सति वस्तुनः अनुमानद्वयबलप्रापितविरुद्धरूपद्वयप्रसङ्गात् अनुमानद्वयेन तस्य तुल्यबलत्वं वर्तते इति कृत्वा अनुमानद्वयबलप्रापितद्वयेन विरुद्धरूपद्वयं स्यात् इति वस्तुनः। प्रबलदुर्बलयोर्विरोधे दुर्बलस्य प्रबलापहृतविषयत्वेन बाधितविशेषणत्वाविधं पक्षदूषणमेवेदं किं हेत्वाभासान्तरकथया। यदि अन्यस्य प्राबल्यम् अन्यस्य दौर्बल्यमिति स्वीक्रियते तर्हि प्रबलेन दुर्बलस्य बाधः भवति। तर्हि बाधितविशेषणत्वरूपं रूपपक्षदोष एव, इत्युक्ते प्रतिज्ञाभास एव, न तु हेत्वाभासः इति। प्रबलदुर्बलयोर्विरोधे दुर्बलस्य प्रबलापहृतविषयत्वेन प्रबलेन बाधितं भवति इति आशयः। बाधितविशेषणत्वाभिधं बाधितविशेषणत्वमेव अस्य वर्तते इति। इत्युक्ते बाधितविशेषणत्वं पक्षस्य भवति, साध्यं बाधितं भवति इति आशयः। पक्षदूषणमेवेदं किं हेत्वाभासान्तरकथया। ननु हेत्वोर्विषयानवगमवेलायाम् आभिमानिकतुल्यबलत्वसम्भवात् तादात्विकं प्रकरणसमत्वं। तादात्विकं नाम अनित्यप्रकरणसमत्वं, सत्प्रतिपक्षस्य अनित्यदोषत्वं। कदा इत्युक्ते यदा नाम प्राबल्यदौर्बल्यविषये निश्चयः नास्ति तदानीं तुल्यबलवत्वम् अस्ति इति भ्रमः भवितुमर्हति इति खलु। हेतोर्विशेषानवगमवेलायाम् आभिमानिकतुल्यबलवत्वसम्भवात् तादात्विकम् तात्कालिकमिति प्रकरणसमत्वं स्यात्। मैवं तदापि बाधितविशेषणत्वस्य सन्देहावस्थैव भवतु। बाधितविशेषणत्वस्य सन्देहः अस्तु तदानीमपि, इत्युक्ते अनित्य इति अन्यः दोषः इति मास्तु, सत्प्रतिपक्षः इति अन्यः दोषः इति मास्तु। बाधे एव अन्तर्भावः अथवा प्रतिज्ञाभासे एव अन्तर्भावः, तस्य सन्दिग्धबाधितविशेषणत्वम् इति अस्तु, दोषान्तरम् अस्तु इति। बाधितविशेषणत्वस्य सन्देहावस्थैव भवतु, न तु जात्यन्तरम् अन्वेषणीयं। जात्यन्तरम् इत्युक्ते हेत्वाभासान्तरम् इति न वक्तव्यम् इति। अन्यथा इति एकया रीत्या, इत्युक्ते प्रतिज्ञाभासे अन्तर्भावं कृत्वा समाधानम्, अथवा अन्यथा सन्दिग्धासिद्धादीनाम् अपि अन्यत्वं न अन्यथा इति अत्रैव योजनीयं। सन्दिग्धासिद्धादीनामपि अन्यत्वं स्यादिति। एवं यदि नाम सन्देहावस्थायां दोषान्तरमिति यदि स्वीक्रियते तर्हि सन्दिग्धासिद्धः इति यदुक्तं तस्यापि हेत्वाभासान्तरत्वं स्यात् इति। सन्दिग्धासिद्धः तत्रापि किं सन्दिग्धविशेषणासिद्धः सन्दिग्धविशेष्यासिद्धः इति भेदाः उक्ताः। तस्य सर्वस्य हेत्वाभासान्तरत्वं स्यात्। तथा नास्ति, असिद्धः इति दोषे एव तस्य अन्तर्भावः कृतः। तद्वत् अत्र बाधितविशेषणत्वरूप अथवा प्रतिज्ञाभासे एव तस्य अन्तर्भावः कर्तुं शक्यते इति। अन्यथा सन्दिग्धासिद्धादीनामपि अन्यत्वं स्यात् इति। अथवा इति किं हेत्वाभासे एव अन्तर्भावः अस्तु इति। इदानीं प्रतिज्ञाभासे अन्तर्भावं कृत्वा उक्तम्, इदानीं हेत्वाभासे अन्तर्भावं करोति। अथवा संशयहेतुरनैकान्तिकः इति अनैकान्तिकस्य लक्षणम् आश्रियते। अनैकान्तिकस्य एवं लक्षणं क्रियते चेत्, नाम संशयहेतुः अनैकान्तिकः इति अनैकान्तिकस्य लक्षणं क्रियते चेत् अनैकान्तिके अन्तर्भावः कर्तुं शक्यते इति। कथं?
साधारणधर्माद् असाधारणधर्माद् विप्रतिपत्तेश्च संशयो भवति। साधारणधर्माद् इत्युक्ते इदानीं अत्रैव उदाहरणमुच्यते। यथा साधारणात् ऊर्ध्वत्वाद् स्थाणुर्वा पुरुषो वा इति। ऊर्ध्वत्वरूपधर्मः स्थाणौ अपि वर्तते पुरुषेऽपि वर्तते। उभयत्र साधारणं भवति इति आशयः। ऊर्ध्वत्वरूपधर्मः ऊर्ध्वत्वम् उभयत्र साधारणं भवति इति आशयः। तेन संशयः भवति इति। ऊर्ध्वत्वं दृष्टं तस्मात् स्थाणुर्वा पुरुषो वा इति संशयः इति। तर्हि तत्र साधारणधर्मात् संशयः, असाधारणधर्मात् संशयः भवति। यथा असाधारणाच्च गन्धवत्वात् पृथिवी नित्या अनित्या वा इति। किं गन्धवत्वं पृथिव्यां वर्तते, किन्तु नित्यत्वं वा अनित्यत्वं वा गन्धवत्वेन निश्चेतुं न शक्यते। तर्हि गन्धवत्वं यत्र नास्ति इत्युक्ते गन्धवत्वाभावत्येव नित्यत्वं वा अनित्यत्वं वा निश्चितम् इति कृत्वा असाधारणधर्मः जातः गन्धवत्वम् इति कृत्वा नित्यो वा अनित्यो वा असाधारणधर्मः इत्युक्ते उभयत्र नास्ति इत्याशयेन। नित्यत्ववती अपि नास्ति अनित्यत्ववती अपि नास्ति इति। यत्र नित्यत्वं निश्चितं पृथिवीं नित्येषु सर्वेषु अपि नास्ति अनित्येषु सर्वेषु अपि नास्ति। एवं गन्धवत्वं नित्येषु सर्वेषु वर्तते वा, आकाशादिषु नास्ति। एवं एवं अनित्येषु सर्वेषु अस्ति वा? सर्वेषु कुत्रापि नास्ति इत्यपि वक्तुं शक्यते खलु। जलादिषु नास्ति, पृथिव्यां कुत्रापि नास्ति इत्यपि वक्तुं शक्यते खलु। कुत्रापि न, पृथिव्याम् अनित्ये वर्तते। पृथिवी इदानीं पक्षभूता। गन्धवत्वात् पृथिवी नित्या वा अनित्या वा इति सन्देहः। अस्तु, असाधारणधर्मात् संशयः भवति। एवं विप्रतिपत्तेश्च संशयः भवति इति। विप्रतिपत्त्या संशयः कथम् इत्युक्ते शब्दः नित्यो वा अनित्यो वा इति संशयः भवितुमर्हति। कथं शब्दः नित्यः किं शब्दत्वात् इति उच्यते एकेन, अन्येन शब्दः अनित्यः कृतकत्वात् इति उच्यते चेत् तत्र विप्रतिपत्त्या किं सन्देहः भवति इति। विप्रतिपत्तेश्च संशयः भवति। यथा साधारणात् ऊर्ध्वत्वात् स्थाणुर्वा पुरुषो वा इति, असाधारणाच्च गन्धवत्वात् पृथिवी नित्या अनित्या वा इति। वादिविप्रतिपत्तेश्च शब्दो नित्यो अनित्यो वा इति। तत्र विप्रतिपत्तिहेतुकः संशयः प्रतिसाधनप्रयोगे प्राप्तः इति अनेकान्तिकेष्वेव प्रकरणसमः अन्तर्भावयितव्यः। यत्र विप्रतिपत्त्या संशयः भवति तत्र शब्दो नित्यो वा अनित्यो वा इत्यादि रीत्या यत्र विप्रतिपत्तिजन्यः संशयः तत्र किं भवति, प्रतिसाधनप्रयोगे इत्युक्ते एकस्य प्रयोगकाले अन्यस्य सन्देहः भवितुमर्हति इति कृत्वा अत्र संशयहेतुः अनैकान्तिकः इति अनैकान्तिके एव प्रकरणसमस्या अथवा सत्प्रतिपक्षस्य अन्तर्भावः कर्तुं शक्यते इति उच्यते। तत्र विप्रतिपत्तिहेतुकः संशयः प्रतिसाधनप्रयोगे प्राप्तः इति अनैकान्तिकेष्वेव प्रकरणसमः अन्तर्भावयितव्यः। कदा अनैकान्तिकेषु अन्तर्भावः भवति इत्युक्ते अनैकान्तिकस्य लक्षणं संशयहेतुः अनैकान्तिकः इति यदा उच्यते तदानीम् अनैकान्तिकेषु अन्तर्भावः कर्तुं शक्यते, अन्यथा नास्ति। तत्र विप्रतिपत्तिहेतुकः संशयः प्रतिसाधनप्रयोगे प्राप्तः इति अनैकान्तिकेष्वेव प्रकरणसमः अन्तर्भावयितव्यः। तस्य च अस्य साधनस्य एकेनैव हेतुना प्रतिकूलसाधने विरुद्धाव्यभिचारी नाम अवान्तरजातिः। यथा क्षित्यादिकं विरुद्धाव्यभिचारी इति अस्ति वा? विरुद्धव्यभिचारी इति प्रसिद्धम्। अस्तु, अत्र तथैव दृश्यते विरुद्धाव्यभिचारी।
नाम कः आशयः इदानीं सत्प्रतिपक्षस्थले कथमस्ति साध्याभावसाधकः प्रतिहेतुः वर्तते चेत् सः सत्प्रतिपक्षः इति विरुद्धस्थले किं साध्याभावसाधकः हेतुरेव अस्ति चेत् तत्र विरुद्धः इति इदानीम् अत्र नाम विरुद्धव्यभिचारी इत्यत्र किं वर्तते इत्युक्ते एक एव हेतुः साध्यस्य साधकः एवं साध्यविरुद्धस्य साधकः साध्य अभावस्य न साध्यविरुद्धस्यापि साधकत्वेन प्रयुक्तश्चेत् नाम अन्येन प्रयोगः क्रियते चेत् नाम एकेनैव प्रयोगः क्रियते इति न अपेक्षते तथा सति किं विरुद्धव्यभिचारी इति दोषः भवति इति साधनस्य एकेनैव हेतुना प्रतिकूलसाधने इत्युक्ते साध्यस्य विरुद्धस्य साधने साध्याभावस्य न विरुद्धव्यभिचारी नाम अवान्तरजातिः यथा क्षित्यादिकं सकर्तृकं कार्यत्वात् घटवत् इत्यत्र क्षित्यादिकं ईश्वरकर्तृकं न भवति कार्यत्वात् घटवत् इति अत्र हि कार्यत्वं घटादिषु सकर्तृकत्वेनैव ईश्वरकर्तृकत्वाभावेनापि व्यभिचरितम् इति ईश्वरकर्तृकत्वाभावश्च सकर्तृकत्वमुखेन ईश्वरं साधयतां तेषां विरुद्ध एव इति विरुद्धाव्यभिचारित्वं कार्यत्वस्य इदानीं क्षित्यादिकं सकर्तृकं कार्यत्वादिति अनुमाने कार्यत्वं सकर्तृकत्वसाधनाय प्रयुक्तं तथैव क्षित्यादिकम् ईश्वरकर्तृकं भवति ईश्वरकर्तृकं न भवति अनीश्वरकर्तृकम् इति वा ईश्वरकर्तृकं न भवति इति यत्र अनुमीयते तत्रापि कार्यत्वं हेतुर्भवति इति तर्हि इदानीं समान नाम हेतुः एक एव किन्तु किं विरुद्धस्य साधकं भवति इति साक्षात् सकर्तृकत्व अभावः नास्ति किम् अनीश्वरत्वम् अथवा अनीश्वरकर्तृकत्वं किन्तु अनीश्वरकर्तृकत्वसाधनेन किं भवति सकर्तृकत्वविरोधः भवति सकर्तृकत्वेन सह विरोधः भवति अत्र हि कार्यत्वं घटादिषु सकर्तृकत्वेन एव ईश्वरकर्तृकत्वाभावेन अपि अव्यभिचरितम् सकर्तृकत्वेन इव एव न सकर्तृकत्वेन इव ईश्वरकर्तृकत्व नाम कार्यत्वं घटादिषु सकर्तृकत्वेन व्याप्तं भवति तद्वद् ईश्वरकर्तृकत्वाभावेनापि व्याप्तं वर्तते अव्यभिचरितं वर्तते इति सकर्तृकत्वेन तर्हि इदानीं तथा उच्यते चेत् विरुद्ध अव्यभिचारी इत्येव नाम सम्यक् भवति खलु सकर्तृकत्वेन इव ईश्वरकर्तृकत्वाभावेनापि अव्यभिचरितम् ईश्वरकर्तृकत्वाभावश्च सकर्तृकत्वमुखेन ईश्वरं साधयतां तेषां विरुद्ध एव इति विरुद्ध अव्यभिचारित्वं कार्यत्वस्य एवं स्थापयामः अस्तु